ॐ से परमात्मने नमः अथ गीताध्यानम् ॐ पाताय प्रतिभूतितां भगवता नारायणेन स्वयं व्यासेन ग्रथितां पुराणमुनिना मध्ये महाभारतम् अद्वैतामृतवर्षिणीं भगवतीम् अष्टादशाध्यायिनीम् अम्ब त्वामनुसन्दधामि भगव गीते भवद्वेषिणीम् नमोऽस्तु ते व्यासविशालबुद्धे हुल्लारविन्दाय तपत्रनेत्र येन त्वया भारततैलपूर्णः प्रज्वालितो ज्ञानमयप्रदीपः प्रपन्नपारिजाताय स्तोत्रवेत्रैकपाणये ज्ञानमुद्राय कृष्णाय गीतामृतदुहे नमः वसुदेवसुदं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णौ वन्दे जगद्गुरुं भीष्मद्रोणतटा जयत्रथजला गान्धारनीलोत्पला शल्यग्राहवती कृपेण वहनी कर्णेन वेलाकुला अश्वत्थामविकर्णघोरमखरा दुर्योधनावर्तिनी स्तोतेना खलु पाण्डवैरणनदी कैवर्तः केशवः पाराशर्यवशः सरोजममलं गीधार्थगन्धोत्कटम् नानाख्यानः केसरं हरिकथा सम्बोधनाबोधितम् लोके सज्जनषड्वदैरहरहः ते भीयमानं मुदा भूयाद्भारतपङ्गजं कलिमल प्रध्वंसिनश्रेयसे मूकं करोति वाचालम् पङ्गुल्लङ्घयदे गिरिं यत्कृपातमहौ वन्दे परमानन्दमाधवम् गीताशास्त्रमिदौ पुण्यं यः पठेत्त्रयदः पुमान् विष्णोः परमवाप्नोति भयशोकादिवर्जितः गीताध्ययनशीलस्य प्राणायामपरस्य च नैव सन्ति हि पापानि पूर्वजन्मकृतानि च मलनिर्मोचनं पुंसां जलस्नानं दिने दिने सहृद्गीताभसे स्नानं संसारमलनाशनं गीता तु गीता कर्तव्या किमन्यैः शास्त्रविस्तरैः या स्वयं पद्मनाभस्य मुखपद्माद्विनिःसृता भारतामृतसर्वस्वं विष्णोर्वक्त्राद्विनिःसृतं गीता गङ्गोदकं पीत्वा पुनर्जन्म न विद्यते सर्वोपनिषतो गावः दुग्धा गोपालनन्दनः पार्थो वत्सुधीर्भोक्ता दुग्धं गीतामृतं महत् एकं शास्त्रं देवहि पुत्रगीतम् एको देवो देवकी पुत्र एव एको मन्त्रस्तस्य नामानि यानि कर्माप्येकन्नतस्य देवस्य सेवा शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनैयोगिभृद्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं यं ब्रह्मा वरुणेन्द्ररुद्रमरुतः सुन्वन्दे दिव्यैस्तवैः वेदैः साङ्गपथक्रमोपनिषदैः गायन्दियं सामगाः
ध्यानावस्थित तद्गतेन मनसा पश्यन्ति यै योगिनः यस्यान्दन्न विदुःसुरासुरगणाः देवाय तस्मै नमः। ॐ श्री परमात्मने नमः। अथ प्रथमोऽध्यायः अर्जुनविषादयोगः। धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेदायुत्सवः मामकाः पाण्डवाश्चैव किमकुर्वद सञ्चय। सञ्जय उवाच दृष्ट्वादु पाण्डवानीकं यूढं दुर्योधनस्तथा आचार्यमुपसङ्गम्य राजा वचनमब्रवीत् पश्यैतां पाण्डुपुत्राणाम् आचार्यमुखदीञ्चमोम् व्यूढान् द्रुपदपुत्रेण तव शिष्येण धीमता अत्र शूरा महेश्वासाः भीमार्जुनसमायुधि युयुधानो विराटश्च द्रुपदश्च महारथः दृष्टकेतुश्चेकितानः काशिराजश्च वीर्यवान् पुरुजेत्कुन्दिभोजश्च शैभ्यश्च नरपुङ्गवः युधामन्युश्च विक्रान्तः उत्तमौजश्च वीर्यवान् सौभद्रो द्रौपदेयाश्च सर्व एव महारथाः अस्माकं तु विशिष्टा ये तान्निबोधद्विजोत्तम नायका मम सैन्यस्य संज्ञातं तान् ब्रवीमि ते भवान् भीष्मश्च कर्णश्च कृपश्च समिदिञ्जयः अश्वत्थामा विकर्णश्च सौमदत्तेस्तथैव च अन्ये च बहवः शूराः मदर्थेत्य नानाशस्त्रप्रहरणाः सर्वे युद्धविशारदाः अपर्यातं ततस्माकं बलं भीष्माभिरक्षितम् पर्यातं द्वितमेतेषां बलं भीमाभिरक्षितम् अयनेषु च सर्वेषु यथा भागमवस्थिताः भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि तस्य सञ्जनयन् हर्षं कुरु वृद्धः पितामहः सिंहनादौ विनद्योच्छैः शङ्गं तद्मौ प्रतापवान् तदशङ्खाश्च वीर्यश्च पणवानकगोमुखाः सहसैवाभ्यहन्यन्त सशब्दस्तु मुलो भवत् ततश्वेतैर्हयैर्युक्ते महादेश्यन्दने स्थितौ माधवः पाण्डवश्चैव दिव्यौ शङ्गौ प्रदग्मतुः पाञ्जजन्यं हृषीकेशः देवदत्तं धनञ्जयः पौण्ड्रं तद्मौ महाशङ्खं भीमकर्मावृकोदरः अनन्तविजयं राजा कुन्दीपुत्रो युधिष्ठिरः नकुलस्सह देवश्च सुघोषमणिपुष्पकौ काश्यश्च परमेश्वासः शिखण्डी च महारथः धृष्टद्युम्नो विराटश्च सात्यकिश्चापराजितः द्रुपदो द्रौपदेयाश्च सर्वशः पृथिवीपते सौभद्रश्च महाबाहुः शङ्खान्तद्भो पृथक् पृथक् सघोषो धार्धराष्ट्राणां हृदयानि व्यधारयत् नभश्च पृथिवीं चैव तुमुलो व्यनुनादयन् अथ व्यवस्थितान् दृष्ट्वा धार्धराष्ट्रान् कपिध्वजः प्रवृत्ते शस्त्रसम्पाते धनुरुद्यम्य पाण्डवः ऋषिकेशं तथा वाक्यम् इतमाह महीपते। अर्जुन उवाच सेनयोरुभयोर्मध्ये रथं स्थापय मेऽच्युत
यावतेतान् निरीक्षेहम् योद्धुकामानवस्थितान् कैर्मया सह योद्धव्यम् अस्मिन् रणसमुद्यमे योत्स्यमानानवेक्षेहम् येतेऽत्र समागताः धार्दराष्ट्रस्य दुर्बुद्धेः युद्धे प्रियचिकीर्षवः सञ्जय उवाच एवमोक्त्वो हृषीकेशः गुडाकेशेन भारत सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमम् भीष्मद्रोणप्रमुखतः सर्वेषां च महीषिताम् उवाच पार्थ पश्यैतान् समवेतान् कुरुनिति तत्रापश्य स्थितान् पार्थः पितृनत पितामहान् आचार्यान् मादुलान् भ्राद्रन् पुत्रान् पौत्रान् सखींस्तथा श्वशुरान् सुहृदश्चैव सेनयोरुभयोरपि तान् समेक्ष्य स कौन्तेयः सर्वान् बन्धूनवस्थितान् कृपया परया विष्टः विषेदन्नितमब्रवीत् अर्जुन उवाच दृष्ट्वेमं स्वजनं कृष्ण युयुत्सं समुपस्थितं सीदन्ति मम गात्राणि मुखं च परिशुष्यति वेपथुश्च शरीरे मे रोमहर्षश्च जायते गाण्डीवं संसते हस्तात् त्वच्छैव परिदह्यते न शक्नोम्यवस्थातुं भ्रमतीव च मे मनः निमित्तानि च पश्यामि विपरीतानि केशव न च श्रेयो नु पश्यामि हत्वा स्वजनमाहवे न काङ्क्षे विजयं कृष्ण न च राज्यं सुखानि च किन्नो राज्येन गोविन्द किं भोगै जीवितेन वा येषामर्ते काङ्क्षितन्नः राज्यं भोगात्सुखानि च तैमेव स्थिता युद्धे प्राणानि च आचार्याः पितरः पुत्राः तथैव च पितामहाः मातुला स्वशुरा पौत्राः श्याला सम्बन्धिनस्तता एतान्नहन्तुमिच्छामि घ्नतोऽपि मधुसूदन अपि त्रैलोक्यराज्यस्य हेतु किं न मघीकृते न हत्यदार्दराश्वान्नः का प्रीदे स जनार्दन पापमेवाश्रया तस्मात् अस्वैदाना ददातायिनः तस्मान्नार्हा वयं हन्तुं धार्दराष्ट्रान् स्वबान्धवान् स्वजनं हि कथं हत्वा सुखिनः श्याम माधव यद्यप्येदेन पश्यन्ति लोभोपहदचेतसः कुलक्षयकृदं दोषं मित्रद्रोहे च पातकम् कथं न ज्ञेयमस्माभिः पापातस्मान्निवर्तितुम् कुलक्षयकृदं दोषं प्रपश्यद्भिर्जनार्दन कुलक्षये प्रणश्यन्ति कुलधर्माः सनातनाः धर्मे नष्टे कुलं कृष्णम् अधर्मोऽभिभवत्युत अधर्माभिभवात् कृष्ण प्रदुष्यन्ति कुलस्त्रियः स्त्रीषु दुष्टा सुवास्नेय जायते वर्णसङ्करः सङ्करो नरकायैव कुलघ्नानां कुलस्य च पतन्ति लुप्तपिण्डोदकक्रियाः दोषैरेदैकुलघ्नानां वर्णसङ्करकारकैः उत्पाद्यन्ते जातिधर्माः कुलधर्माश्च शाश्वताः उत्पन्नकुलधर्माणां मनुष्याणां जनार्दन नरके नियतौ वासः भवदीत्यनुशुश्रुम अहो बदमहत्पापं कर्तौ व्यवसिता वयं यद्राज्यसुखलोभेन
अन्दं स्वजनमुद्यताः यदि माम प्रतीकारम् अशस्त्रं शस्त्रपाणयः धार्तराष्ट्रारणे हन्युः तन्मे क्षेमतरं भवेत्। सञ्जय उवाच एवमुक्त्वार्जुनः सङ्ख्ये ततोपस्त उपाविशत् विसृज्य सशरं चापम् शोकसंविघ्नमानसः। श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अर्जुनविषादयोगो नाम प्रथमोऽध्यायः। ॐ श्रीपरमात्मने नमः। अथ द्वितीयोऽध्यायः साङ्ख्ययोगः। सञ्जय उवाच सन्तता कृपया विष्टम् अष्टपूर्णाकुलेक्षणम् विषेदन्दमितौ वाक्यम् उवाच मधुसूदनः। श्रीभगवानुवाच कुत स्वाकश्मलमितम् विषमे समुपस्थितम् अनार्यजुष्टमस्वर्ग्यम् अकीर्तिकरमर्जुन क्लैब्यम् मात्मगमः पार्थ नैतत्त्वय्युपपद्यते। क्षुद्रम् हृदय दौर्बल्यम् त्यक्त्वोत्तिष्ठ परन्तप। अर्जुन उवाच कथम् भीष्ममहम् सङ्ख्ये द्रोणम् च मधुसूदन यक्षुभिः प्रीतियोत्स्यामि पूजार्हा वरिसूदन। गुरूनः त्वाहि महानुभावान् श्रेयो भोक्तुम् भैष्यमपि ह लोके अत्वार्थकाम् मां सुगुरूनिहैव कुञ्जीय भोगान् रुधिरप्रदिग्धान्। तथैतद्विद्मः कतरन्नो गरीयः यद्वा जयेम यति वा नो जयेयुः। ज्ञानेव हत्वा न जिजीविषामः तेव स्थिताः प्रमुखे धार्दराष्ट्राः। आर्पण्यदोषो बहदस्वभावः पृच्छामि त्वान् धर्मसम्मूढचेताः। यश्रेयस्यान्निश्चितम् ब्रूहि तन्मे शिष्यस्तेऽहम् साधिमान् त्वाम् प्रपन्नम्। न हि प्रपश्यामि ममापनुद्यात् इच्छोऽहमुच्छोषणमिन्द्रियाणाम्। अवाप्य भूमावसपद्मवृद्धम् राज्यम् सुराणामपि चाधिपत्यम्। सञ्जय उवाच एवमुक्त्वा हृषीकेशम् गुडाकेशः परन्तप नयोस इति गोविन्दम् उक्त्वा तूष्णीम् बभूवः। तमुवाच हृषीकेशः प्रहसन्निव भारत तेनयोरुभयोर्मध्ये विषीदन्तमितौ वचः। श्रीभगवानुवाच अशोष्यानन्वशोष्यस्त्वम् प्रज्ञावादां च भाषसे गदासो न गदाशुश्च न त्वेवाहं जातु नासं न त्वन्ने मे जनाधिपाः। न चैव न भविष्यामः सर्वे वयमतः परम्। देहिनोऽस्मिन् यथा देहे कौमारै यौवनञ्जरा तथा देहान्तरप्राप्तिः धीरस्तत्र न मुह्यति। मात्रा स्पर्शास्तु कौन्तेय शीतोष्णसुखदुःखदाः। आगमापायिनो नित्याः तां स्थितिक्षस्व भारत यं हि न व्यथयन्त्येते पुरुषं पुरुषर्षभ। समदुःखसुखं धीरम् सोमृतत्वाय कल्पते नास्ततो विद्यते भावः नाभावो विद्यते सतः। उभयोरपि दृष्टोऽन्तः पुनयोस्तत्त्वदर्शिभिः अविनाशुदु तद्विद्धि येन सर्वमिदं ततम् विनाशमव्ययस्यास्य न कश्चित् कर्तुमर्हति।
अन्तवन्त इमे देहाः नित्यस्योक्ताः शरीरिणः अनासिनो प्रमेयस्य तस्माद्युद्यस्व भारत ययेनौ वेति हन्तारम् यश्चैनम् मन्यते हतम् उभौ तौ न विजानीतः नायम् हन्ति न हन्यते न जायते म्रियते वा कदाचित् नायौ भूत्वा भविता वा न भूयः अजो नित्यशाश्वतोऽयम् पुराणः न हन्यते हन्यमाने शरीरे वेदा विनाशिनम् नित्यम् ययेनमजमव्ययम् कथः स पुरुषः पार्थ गङ्गादयति हन्दिकम् वासांसि जीर्णानि यथा विहाय न वाणि गृह्णाति नरोपराणि तथा शरीराणि विहाय दीनानन्यानि सह्यादि न वाणि देयि नैनम् छिन्दन्ति सस्त्राणि नैनम् दहति पावकः न चैनम् क्लेतयन्त्यापः न शोषयति मारुतः अच्छेद्योद्यमदाह्योह्यम् अक्लेद्योत्सोष्य एव च नित्यः सर्वगतस्थाणुः अचलोऽयम् सनातनः अव्यक्तोऽयमचिन्त्योऽयम् अविकार्योऽयमुच्यते तस्मादेवौ विदित्वैनम् नानुशोचितुमर्हसि अथ चैनम् नित्यजातम् नित्यौ वा मन्यसे मृतम् तथापि त्वम् महाबाहो नैवम् शोचितुमर्हसि जातस्य हि ध्रुवो मृत्युः ध्रुवम् जन्म मृतस्य च तस्मादपरिहारेऽर्थे न त्वम् शोचितुमर्हसि अव्यक्तादीनि भूतानि व्यक्तमद्यानि भारत अव्यक्तनिधनान्येव तत्र परिदेवना आश्चर्यवत् पश्यति कश्चिदेनम् आश्चर्यवत् वदति तथैव चान्यः आश्चर्यवच्चैनमन्यः शृणोति श्रुत्वाप्येनौ वेदनश्चैव कश्चित् देहे नित्यमवध्योऽयम् देहे सर्वस्य भारत तस्मात् सर्वाणि भूतानि न त्वम् शोचितुमर्हसि स्वधर्ममभिचावेश्य न विकम्पितुमर्हसि धर्म्याद्धियुद्धाश्रेयोऽन्यत् क्षत्रियस्य न विद्यते यदृच्छया चोपपन्नम् स्वर्गद्वारमपावृतम् सुखिनः क्षत्रियाः पार्थ लभन्ते युद्धमीदृशम् अत चेत्त्वमिमम् धर्म्यम् सङ्ग्रामम् न करिष्यसि तदस्वधर्मम् कीर्तिम् च हित्वा पापमवाप्यसि अकीर्तिम् चापि भूतानि कथयिष्यन्ति देव्ययाम् सम्भावितस्य च कीर्तिः मरणादतिरिच्यते भयात्रणातु परतम् मन्त्यन्ते त्वाम् महारथाः येषाम् च त्वम् बहुमतः भूत्वा याससि लाघवम् अवाच्य वादांश बहून् वधिष्यन्ति तवाहिताः निन्दन्तस्तव सामर्थ्यम् ततो दुःखतरम् नु किम् अतो वा प्राप्स्यसि स्वर्गम् जित्वा वा भोक्ष्यसि महीम् तस्मादुत्तिष्ठ कौन्तेय युद्धाय कृतनिश्चयः सुखदुःखे समे कृत्वा लाभालाभौ जयाजयौ तदा पथो युद्धाय युज्यस्व नैवम् पापमवाप्स्यसि एषा देभिहिता सङ्ख्ये बुद्धिर्योगे त्रिमां शृणु बुद्ध्या युक्तो यया पार्थ कर्मबन्धम् प्रहास्यसि नेहाभिक्रमनाशोऽस्ति प्रत्यवायो न विद्यते स्वल्पमप्यस्य धर्मस्य त्रायते महतो भयात् व्यवसायात्मिहा बुद्धिः एकेह कुरु नन्दन बहुशाखा ह्यनन्दाश्च
बुद्धयो व्यवसायिनां यामिमां पुष्पितौ वाचं प्रवदन्त्य विपश्चितः वेदवादरतः पार्थ नान्यतस्तीति वादिनः कामात्मानस्वर्गपराः जन्मकर्मफलस्रतां क्रियाविशेषबहुलां भोगैश्वर्यगतिं प्रति भोगैश्वर्यप्रसक्तानां तयापहृदचेदसां व्यवसायात्मिका बुद्धिः समाधौ न निबध्यते त्रैगुण्यविषया वेदाः त्रैगुण्यो भवार्जुन निर्द्वन्द्वो नित्यसत्त्वस्तः निर्योगक्षेम आत्मवान् यावानर्त उदपाने सर्वदस्सम्प्लुतोदके तावान् सर्वेषु वेदेषु ब्राह्मणस्य वीरः कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफलहे दुर्भूः मा ते सङ्गोस्त्वकर्मणि योगस्थः कुरु कर्माणि सङ्गं त्यक्त्वा धनञ्जय सिद्ध्यस्तिद्योत्तमो भूत्वा समत्वं योग उच्यते दूरेण ह्यवरं कर्म बुद्धियोगाद्धनञ्जय बुद्धौ शरणमन्विच्छ कृपणाः फलहेतवः बुद्धियुक्तो जहातीह उभे सुहृददुष्कृते तस्माद् योगाय युज्यस्व योगः कर्म सुकौशलम् कर्मजं बुद्धियुक्ता हि फलं त्यक्त्वा मनीषिणः जन्मबन्धविनिर्मुक्ताः पदं गच्छन्त्यनामयं यदा देमोहकलिलं बुद्धिर्व्यततिरिष्यति तथा गन्धासि निर्वेदं श्रोतव्यस्य श्रुतस्य च श्रुति विप्रतिपन्नाति यदा स्थास्यति निश्चला समाधावचला बुद्धिः तथा योगमवाप्यसि अर्जुन उवाच स्थितप्रज्ञस्य का भाषा समाधिस्थस्य केशव सिदधिः किं प्रभाषेत विनाशेत व्रजेत किं श्रीभगवानुवाच प्रजहाति यथा कामान् सर्वान् पार्थ मनोगतान् आत्मन्येवात्मना तुष्टः स्थितप्रज्ञस्ततोचते दुःखेष्वनुविघ्नमनाः सुखेषु विगतस्पृहः वेदरागभयक्रोधः सिदधीर्मुनिरुच्यते यः सर्वत्रा नभिस्नेहः तत्तप्राप्य शुभाशुभम् नाभिनन्दति न द्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता यथा संहरदे चायं कूर्मोऽङ्गानीव सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यः तस्य प्रज्ञा प्रतिष्ठिता विषया विनिवर्तन्ते निराहारस्य देहिनः रसवर्जं रसोऽप्यस्य परं दृष्ट्वा निवर्तते यततो ह्यपि कौन्तेय पुरुषस्य विपश्चितः इन्द्रियाणि प्रमाथीनि हरन्दे प्रसभं मनः तानि सर्वाणि संयम्य युक्त आसीत मत्परः वशे हि यस्येन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता ध्यायते विषयान् पुंसः सङ्गस्तेषूपजायते सङ्गात् सञ्जायते कामः कामाक्रोधोऽपि जायते क्रोधाद्भवति सम्मोहः सम्मोहास्प्रदिविभ्रमः स्मृदिभ्रंशाद्बुद्धिनाशः बुद्धिनाशात् प्रणश्यते रागद्वेषवियुक्तैस्तु विषयानिन्द्रियैः शरन् आत्मवश्यैर्विधेयात्मा प्रसादमधिगच्छते प्रसादे सर्वदुःखानां हानिरस्योपजायते
प्रसन्न चेतसो ह्याचो बुद्धिः पर्यवतिष्ठते नास्ति बुद्धिरयुक्तस्य न चायुक्तस्य भावना न चाभावयतः शान्तिः अशान्तस्य कुतः सुखम् इन्द्रियाणां हि चरतां यन्मनोऽनुविधीयते ततस्य हरदि प्रज्ञां वायुर्नावमिवाम्भसि तस्माद्यस्य महाबाहो निगृहीतानि सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यः तस्य प्रज्ञा प्रतिष्ठिता ज्ञानिशा सर्वभूतानां तस्याञ्जागर्ति संयमे यस्याञ्जाग्रति भूतानि तानिशा पश्यतो मुनेः आपूर्यमाणमचलप्रतिष्ठम् समुत्रमापः प्रविशन्ति यद्वत् तद्वत् कामायं प्रविशन्ति सर्वे स शान्तिमाप्नोति न कामकामी विहाय कामान्यः सर्वान् पुमां शरति निःस्पृहः निर्ममो निरहङ्कारः स शान्तिमधिगच्छति एषा भ्रामे स्थितिः पार्थ नैनां प्राप्य विमोह्यते स्थित्वास्यामन्धकालेऽपि ब्रह्मनिर्वाणमृच्छते ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्याया योगशास्त्रे श्रीकृष्णार्जुनसंवादे साङ्ख्ययोगो नाम द्वितीयोऽध्यायः ॐ श्रीपरमात्मने नमः अथ तृतीयोऽध्यायः कर्मयोगः अर्जुन उवाच जायसे चेत् कर्मणस्ति मदा बुद्धिर्जनार्दन तत्किं कर्मणि घोरे मां नियोजयसि केशव व्यामिश्रेणेव वाक्येन बुद्धिं मोहयसीव मे तत्ततौ तदेकौ वदनिश्चित्य येन श्रेयोऽहमाप्नुयाम् श्रीभगवानुवाच लोकेऽस्मिन् द्विता निष्ठा पुरा प्रोक्ता मया नग ज्ञानयोगेन सङ्ख्यानां कर्मयोगेन योगिनां न कर्मणामनारम्भात् नैष्कर्म्यं पुरुषोऽश्नुते न स सन्न्यसना देव सिद्धिं समधिगच्छति न हि कश्चित्क्षणमपि जातु तिष्ठत्य कर्म कृते कार्यदेह्यवशः कर्म सर्वः प्रकृतिजैर्गुणैः कर्मेन्द्रियाणि संयम्य ययास्ते मनसा स्मरन् इन्द्रियार्तान् विमूढात्मा नित्याचारस्त उच्यते यस्मिन्द्रियाणि मनसा नियम्यारभतेऽर्जुन कर्मेन्द्रियैः कर्मयोगम् असक्तस्त विशिष्यते नियतं कुरु कर्म त्वं कर्म ज्याह्योह्य कर्मणः शरीरयात्रापि च ते प्रसिद्ध्येत कर्मणः यज्ञार्तात् कर्मणोऽन्यत्र लोकोऽयं कर्म बन्धनः तदर्थं कर्म कौन्तेय मुक्तसङ्गस्त्वमाचर सह यज्ञा प्रजा सृष्ट्वा पुरोवाच प्रजापतिः अनेन प्रसविष्यध्वं येषवोत्तिष्ठकामदुःख देवान् भावयतानेन ते देवा भावयन्तु वः परस्परं भावयन्तः श्रेयः परमवाप्यथ इष्टान् भोगान् हि वो देवाः दास्यन्ते यज्ञभाविताः दैर्दत्तान प्रदात्यैभ्यः यो भुङ्क्ते तेन एव सह यज्ञशिष्टाशिनः सन्तः मुच्यन्ते सर्वकिल्बिषैः भुञ्जते ते त्वघं पापाः ये पचन्त्यात्मकारणात् अन्नाद्भवन्ति भूतानि पर्जन्यादन्नसम्भवः यज्ञाद्भवति पर्जन्यः
यज्ञकर्म समुद्भवः कर्म ब्रह्मोद्भवौ विद्धि ब्रह्माक्षरसमुद्भवम् तस्मात् सर्वततम् ब्रह्म नित्यै यज्ञे प्रतिष्ठितम् एवम् प्रवर्तितम् चक्रम् नानुवर्तयतीह यः अघायुरिन्द्रिया रामः मोघम् पार्थ स जीवते यस्मात् मरदिरेवे स्याद् आत्मतृप्तश्च मानवः आत्मन्येव च सन्तुष्टः तस्य कार्यन्न विद्यते नैव तस्य कृतेनार्थः नाकृतेनेह कश्चन न चास्य सर्वभूतेषु कश्चिदर्थव्यपाश्रयः तस्मादसक्तः सततम् कार्यम् कर्म समाचर असक्तो ह्याचरन् कर्म परमाप्नोति पुरुषः कर्मणैव हि संसिद्धिम् आस्थिता जनकादयः लोकसङ्ग्रहमेवापि सम्पश्यन् कर्तुमर्हसि यद्यदाचरदि श्रेष्ठः तत्तदेवेतरो जनः स्वयप्रमाणम् कुरुते लोकस्तदनुवर्तते न मे पार्थासि कर्तव्यम् त्रिलोकेषु किञ्चन नानावाप्तव्यम् वर्तयेव च कर्मणि यदि ह्ययन्न वर्तेयम् जातु कर्मण्यतन्त्रितः मम वर्त्मानुवर्तन्ते मनुष्या पार्थ सर्वशः उत्तीर्येयुर्मे लोकान् न कुर्यान् कर्म चेतहम् शङ्करस्य च कर्ता स्याम् उपहन्यामि माः प्रजाः तत्ता कर्मण्य विद्वांसः यथा कुर्वन्ति भारत कुर्याद्विद्वान् तथा सक्तः शिकीर्षिर्लोकसङ्ग्रहम् न बुद्धिभेदम् जनयेद् अज्ञानम् कर्म सङ्गिनाम् जोषये सर्वकर्माणि विद्वान् युक्तः समाचरन् प्रहृदे क्रियमाणानि गुणै कर्माणि सर्वशः अहङ्कारविमूढात्मा कर्ताहमिति मन्यते तत्त्ववेत्तु महाबाहो गुणकर्मविभागयोः गुणागुणेषु वर्तन्ते इति मत्वा न सज्जते प्रहृदिर्गुणसम्मूढाः सज्जन्ते गुणकर्मसु तान् कृष्णविदो मन्दान् कृष्णभिन्न विचालयेत् मयि सर्वाणि कर्माणि सन्न्यस्याद्यात्मचेतसा निराशीर्निर्ममो भूत्वा युध्यस्व विगदज्वरः ये मे मदमिदन्नित्यम् अनुतिष्ठन्ति मानवाः श्रद्धावन्तो न सूयन्तः मुच्यन्ते तेऽपि कर्मभिः ये त्वेदभ्यसूयन्तः नानुतिष्ठन्ति मे मतम् सर्वज्ञानविमूढां तान् विद्धि नष्टान् चेतसः सदृशम् चेष्टते स्वस्याः प्रहृदेर्ज्ञानवानपि प्रहृदै यान्ति भूतानि निग्रहः किम् करिष्यति इन्द्रियैस्येन्द्रियैस्यार्थे रागद्वेषौ व्यवस्थितौ तयोर्नवशमागच्छेत् तौ ह्यस्य परिपन्थिनौ श्रेयान् स्वधर्मो विगुणः परधर्मात्मनुष्ठितात् स्वधर्मे निधनम् श्रेयः परधर्मो भयावहः अर्जुन उवाच हस्केन प्रयुक्तोऽयम् पापम् चरति पुरुषः अनिच्छिनपि वार्ष्णेय बलादिव नियोजितः श्रीभगवानुवाच काम एष क्रोध एषः रजोगुणसमुद्भवः महाशनो महापाप्मा विद्धेनमिह वैरिणम् धूमेनाव्रियते वह्निः यथा दर्शो मलेन च यथोल्बेनावृतो गर्भः
तमावृतम् आवृतं ज्ञानमेतेन ज्ञानिनो नित्यवैरिणा कामरूपेण कौन्तेय दुष्पूरेण नलेन च इन्द्रियाणि मनो बुद्धिः अस्यादिष्टानमुच्यते एतैर्विमोहयत्येषः ज्ञानमावृत्य देहिनम् तस्मात् ममेन्द्रियाण्यादौ नियम्य भरदर्शभ पापमानं प्रजहिह्येनं ज्ञानविज्ञाननाशनम् इन्द्रियाणि पराण्याहुः इन्द्रियेभ्यः परं मनः मनसस्तु परा बुद्धिः यो बुद्धिः परतस्तु सः एवं बुद्धिः परं बुद्ध्वा संस्तभ्यात्मानमात्मना जहि शत्रुं महाबाहो कामरूपं दुरासतम् ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्याया योगशास्त्रे श्रीकृष्णार्जुनसंवादे कर्मयोगो नाम तृतीयोऽध्यायः। ॐ श्रीपरमात्मने नमः। अथ चतुर्थोऽध्यायः ज्ञानकर्मसन्न्यासयोगः। भगवानुवाच इमौ विवस्वते योगम् प्रोक्तवानहमव्ययम् विवस्वाननवेभ्याः मनोरिक्ष्वाह विब्रवीत् एवम् परम्परा प्राप्तम् इमम् राजर्षयो विदुः सकाले नेह महता योगो नष्ट परन्तप स एवायम् मया तेद्य योगः प्रोक्तः पुरातनः भक्तोऽसि मे सखा चेति रहस्यम् ह्येददुत्तमम्। अर्जुन उवाच अपरम् भवतो जन्म परम् जन्म विवस्वतः अथ मे तद्विजानीयाम् त्वमादौ प्रोक्तवानिति। श्रीभगवानुवाच बहूनि मे व्यतीतानि जन्मानि तव चार्जुन तान्यहौ वेद सर्वाणि न त्वौ वेत्थ परन्तप अजोऽभि सन्नव्ययात्मा भूतानामीश्वरोऽपि सन् सकृतिं त्वामधिष्ठाय सम्भवाम्यात्ममायया यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानमधर्मस्य तदात्मानं सृजाम्यहम् परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्मसंस्थापनार्थाय सम्भवामि युगे युगे जन्म कर्म च मे दिव्यम् एवं यो वेति तत्त्वतः त्यक्त्वा देहं पुनर्जन्म नैति मामेति सोऽर्जुन वेदरागभयक्रोधाः मन्मया मामुपाश्रिताः बहवो ज्ञानतपसा पूता मद्भावमागताः ये यथा मां प्रबध्यन्ते तां तथैव भजाम्यहम् मम वर्त्मानुवर्तन्ते मनुष्याः पार्थ सर्वशः कर्मणां सिद्धिं यजन्त इव देवताः क्षिप्रं हि मानुषे लोके सिद्धिर्भवति कर्मजां चादुर्वर्ण्यं मया सृष्टं गुणकर्म विभागशः तस्य कर्तारमपि मां यद्यकर्तारमव्ययम् न मां कर्माणि लिम्पन्ति न मे कर्म फले स्पृहा इति मायोऽपि जानाति कर्मभिर्न सबध्यते एवं ज्ञात्वा कृतं कर्म पूर्वैरपि मुमुक्षुभिः कुरु कर्मैव तस्मात्त्वं पूर्वैः पूर्वतरं कृतं किं कर्म किमकर्मेति अवयोऽप्यत्र मोहिताः तत्ते कर्म प्रवक्ष्यामि यज्ञात्वा मोक्षसे शुभात् कर्मणो ह्यपि बोद्धव्यम् बोद्धव्यं च विकर्मणः अकर्मणश्च बोद्धव्यम् गहना कर्मणो गतिः
कर्मण्यः कर्म यः पश्येद् अकर्मणि च कर्म यः सबुद्धिमान् मनुष्येषु संयुक्तः कृष्णकर्मकृत् यस्य सर्वे समारम्भाः कामसङ्कल्पवर्जिताः ज्ञानाग्निदत्तकर्माणम् समाहुः पण्डितम् बुधाः यत्वा कर्मफलासङ्गम् नित्यतृप्तो निराश्रयः कर्मण्यभिः प्रवृत्तोऽपि नैव किञ्चित् करोति सः निराशीर्यत चित्तात्मा त्यक्त सर्वपरिग्रहः शारीरम् केवलम् कर्म कुर्वन्नाप्नोति किल्बिषम् यदृच्छालाभसन्तुष्टः द्वन्द्वातीतो विमत्सरः समसिद्धावसिद्धौ च कृत्वापि न निबध्यते गदसङ्गस्य मुक्तस्य ज्ञानावस्थितचेतसः यज्ञायाचरदः कर्म समग्रम् प्रविलीयते ब्रह्मार्पणम् ब्रह्म हविः ब्रह्माग्नौ ब्रह्मणाहुतम् ब्रह्मैव तेन गन्तव्यम् ब्रह्मकर्म समाधिना दैवमेवापरे यज्ञम् योगिनः पर्युपासते ब्रह्माग्नावपरे यज्ञम् यज्ञेनैवोपजुह्वते श्रोत्रादीनिन्द्रियाण्यन्ये संयमाग्निषु जुह्वते शब्दादीन् विषयानन्ये इन्द्रियाग्निषु जुह्वते सर्वाणीन्द्रियकर्माणि प्राणकर्माणि चापरे आत्मसंयमयोगाग्नौ जुह्वते ज्ञानदीपिते द्रव्ययज्ञास्तपो यज्ञाः योगयज्ञास्तथा परे स्वाध्यायज्ञानयज्ञाश यतयस्संस्थितव्रताः अपाने जुह्वते प्राणम् प्राणेपानम् तथा परे प्राणापानगदे रुद्ध्वा प्राणायामपरायणाः अपरे नियताहाराः प्राणान् प्राणेषु जुह्वते सर्वेऽपि ते यज्ञवितः यज्ञक्षपितकल्मषाः यज्ञशिष्टामृदभुजः यान्ते ब्रह्म सनातनम् नायल्लोकोऽस्य यज्ञश्च कुतोऽन्यः कुरु सत्तम एवम् बहुविधा यज्ञाः पितता ब्राह्मणो मुखे कर्मजान् विद्धितान् सर्वान् एते श्रेयान् द्रव्यमयाद्यज्ञात् ज्ञानयज्ञः परन्तप सर्वम् कर्माखिलम् पार्थ ज्ञाने परिसमाप्यते तद्विद्धि प्रणिपातेन परिप्रश्नेन सेवया उपदेक्ष्यन्ति ते ज्ञानम् ज्ञानिनस्तत्त्वदर्शिनः यज्ञात्वा न पुनर्मोहम् एवैयास्यसि पाण्डव येन भूतान्यशेषेण द्रक्षस्यात्मन्यथो मयि अपि चेदसि पापेभ्यः सर्वेभ्यः पापकृत्तमः सर्वज्ञानप्लवेनैव वृजिनम् सन्दर्श्यसि यथेधान्ति समिद्धोऽग्निः भस्मसात् कुरुतेऽर्जुन ज्ञानाग्निः सर्वकर्माणि भस्मसात् कुरुते तथा न हि ज्ञानेन सदृशम् पवित्रमिह विद्यते तत्त्वयै योगसंसिद्धः कालेनात्मनि विन्दति श्रद्धा वाल्लभते ज्ञानम् तत्परस्तम्यतेन्द्रियः ज्ञानल्लब्ध्वा परां शान्तिम् अचिरेणाधिगच्छति अज्ञश्च श्रद्धधानश्च संशयात्मा विनश्यति नायल्लोकोऽस्ति न परः न शोकं संशयात्मनः योगसन्न्यस्तकर्माणम् ज्ञान च सञ्चिन्न संशयम् आत्मवन्तन्न कर्माणि निबध्नन्ति धनञ्जय तस्मादज्ञानसम्भूतम् हृत्सञ्ज्ञानासीनात्मनः
ಸ್ಥಿತ್ವೈನಂ ಸಂಶಯ ಯೋಗಂ ಆತಿಷ್ಠೋ ತಿಷ್ಠ ಭಾರತ. ಓಂ ತತ್ಸದಿತಿ ಶ್ರೀಮದ್ಭಗವದ್ಗೀತಾಸು ಉಪನಿಷತ್ಸು ಬ್ರಹ್ಮವಿದ್ಯಾಯಾ ಯೋಗಶಾಸ್ತ್ರೇ ಶ್ರೀಕೃಷ್ಣಾರ್ಜುನ ಸಂವಾದೆ ಜ್ಞಾನಕರ್ಮಸನ್ಯಾಸಯೋಗೋ ನಾಮ ಚತುರ್ಥೋಧ್ಯಾಯಃ. ಓಂ ಶ್ರೀ ಪರಮಾತ್ಮನೇ ನಮಃ. ಅಥ ಪಂಚಮೋಧ್ಯಾಯಃ ಕರ್ಮಸನ್ಯಾಸಯೋಗಃ. ಅರ್ಜುನ ಉವಾಚ ಸನ್ಯಾಸಂ ಕರ್ಮಣಾಂ ಕೃಷ್ಣ ಪುನರ್ಯೋಗಂ ಚ ಸಂಸತಿ ಯಚ್ಛ್ರೇಯಯೇತಯೋರೇಕಂ ತನ್ಮೇ ಬ್ರೂಹಿ ಸುನಿಶ್ಚಿತಂ. ಶ್ರೀ ಭಗವಾನುವಾಚ ಸನ್ಯಾಸಕರ್ಮಯೋಗಶ್ಚ ನಿಶ್ರೇಯಸಕರಾವುಭೌ ತಯೋಸ್ತು ಕರ್ಮ ಸನ್ಯಾಸಾತ್ ಕರ್ಮಯೋಗೋ ವಿಶಿಷ್ಯತೆ ಜ್ಞೇಯಸ್ಥ ನಿತ್ಯ ಸನ್ಯಾಸಿ ಯೋ ನ ದ್ವೇಷಿ ನ ಕಾಂಕ್ಷತೆ ನಿರ್ದ್ವಂದ್ವೋ ಹಿ ಮಹಾಬಾಹೋ ಸುಖಂ ಬಂಧಾತ್ ಪ್ರಮುಚ್ಯತೆ. ಸಾಂಖ್ಯ ಯೋಗೋ ಪೃಥಗ್ ಬಾಲಾಃ ಪ್ರವದಂತಿ ನ ಪಂಡಿತಾಃ ಏಕಮಭ್ಯಾಸಿತಃ ಸಮ್ಯಕ್ ಉಭಯೋರ್ವಿಂದತೆ ಫಲಂ. ಯತ್ ಸಾಂಖ್ಯೈ ಪ್ರಾಪ್ಯತೆ ಸ್ಥಾನಂ ತತ್ ಯೋಗೈರಪಿ ಗಮ್ಯತೆ. ಏಕಂ ಸಾಂಖ್ಯಂ ಚ ಯೋಗಂ ಚ ಯಃ ಪಶ್ಯತಿ ಸ ಪಶ್ಯತೆ ಸನ್ಯಾಸ ದುಃಖಮಾಪ್ತುಮಯೋಗತಃ ಯೋಗಯುಕ್ತೋ ಮುನಿರ್ಬ್ರಹ್ಮ ನಚಿರೇಣಾಧಿಗಚ್ಛತೆ. ಯೋಗಯುಕ್ತೋ ವಿಶುದ್ಧಾತ್ಮ ವಿಜಿತಾತ್ಮ ಜಿತೇಂದ್ರಿಯಃ ಸರ್ವಭೂತಾತ್ಮ ಭೂತಾತ್ಮ ಕುರ್ವನ್ನಪಿ ನ ಲಿಪ್ಯತೆ ನೈವ ಕಿಂಚಿತ್ ಕರೋಮೀತಿ ಯುಕ್ತೋ ಮನ್ಯೇತ ತತ್ವವಿತ್. ಪಶ್ಯನ್ ಶೃಣ್ವನ್ ಸ್ಪೃಶನ್ ಜಿಘ್ರನ್ ಅಶ್ನನ್ ಗಚ್ಚನ್ ಸ್ವಪನ್ ಸ್ವಸನ್ ಪ್ರಲಪನ್ ವಿಸೃಜನ್ ಗೃಣ್ಣನ್ ಉನ್ಮಿಷನ್ ನಿಮಿಷನ್ನಪಿ ಇಂದ್ರಿಯಾಣೇಂದ್ರಿಯಾರ್ಥೇಷು ವರ್ತಂತ ಇತಿ ಧಾರಯನ್. ಬ್ರಹ್ಮಣ್ಯಾಧಾಯ ಕರ್ಮಾಣಿ ಸಂಗಂ ತ್ಯಕ್ತ್ವಾ ಕರೋತಿ ಯಃ ಲಿಪ್ಯತೇನ ಸ ಪಾಪೇನ ಪದ್ಮಪತ್ರಮಿವಾಂಬಸ ಹಾಯೇನ ಮನಸಾ ಬುದ್ಧ್ಯಾ ಕೇವಲೈರಿಂದ್ರಿಯೈರಪಿ. ಯೋಗಿನಃ ಕರ್ಮ ಕುರ್ವಂತಿ ಸಂಗಂ ತ್ಯಕ್ತ್ವಾತ್ಮಶುದ್ಧಯೇ ಯುಕ್ತ ಕರ್ಮ ಫಲಂ ತ್ಯಕ್ತ್ವಾ ಶಾಂತಿಮಾಪ್ನೋತಿ ನೈಷ್ಠಿಕೀ. ಅಯುಕ್ತ ಕರ್ಮಕಾರೇಣ ಫಲೇ ಸಕ್ತೋ ನಿಬಧ್ಯತೆ. ಸರ್ವಕರ್ಮಾಣಿ ಮನಸಾ ಸನ್ಯಸ್ಯಾಸ್ತೇ ಸುಖೌವಶೀ ನವದ್ವಾರೇ ಪುರೇ ದೇಹಿ ನೈವ ಕುರ್ವನ್ನ ಕಾರಯನ್ ನ ಕರ್ತೃತ್ವನ್ ನ ಕರ್ಮಾಣಿ ಲೋಕಸ್ಯ ಸೃಜದಿ ಪ್ರಭುಃ. ನ ಕರ್ಮ ಫಲ ಸಂಯೋಗಂ ಸ್ವಭಾವಸ್ಥೋ ಪ್ರವರ್ತತೆ ನಾದತ್ತೇ ಕಶ್ಯಚಿತ್ ಪಾಪಂ ನ ಚೈವ ಸುಕೃತೌ ವಿಭುಃ. ಅಜ್ಞೇನಾನಾವೃತಂ ಜ್ಞಾನಂ ತೇನ ಮುಹ್ಯಂತಿ ಜಂತವಃ. ಜ್ಞಾನೇನ ತೋ ತದಜ್ಞಾನಂ ಯೇಷಾಂ ನಾಶಿತಮಾತ್ಮನಃ ತೇಷಾಮಾದಿತ್ಯವಜ್ಞಾನಂ ಪ್ರಕಾಶಯತಿ ತತ್ಪರಂ. ತದ್ಬೋಧ್ಯಸ್ಯ ತದಾತ್ಮನಃ ತನ್ನಿಷ್ಠಾ ತತ್ಪರಾಯಣಃ. ಗಚ್ಚಂತ್ಯ ಪುನರಾವೃತ್ಯಂ ಜ್ಞಾನ ನಿರ್ಧೂತ ಕಲ್ಮಷಾಃ. ವಿದ್ಯಾ ವಿನಯ ಸಂಪನ್ನೇ ಬ್ರಾಹ್ಮಣೇ ಗವಿಹಸ್ತಿನೇ ಶುನೇಚ್ಚೈವ ಸ್ವಪಾಕೇ ಚ ಪಂಡಿತಾ ಸಮದರ್ಶಿನಃ. ಇಹೈವ ದೈರ್ಜಿತಃ ಸರ್ಗಃ ಯೇಷಾಂ ಸಾಮ್ಯೇ ಸ್ಥಿತಂ ಮನಃ. ನಿರ್ದೋಷಂ ಹಿ ಸಮಂ ಬ್ರಹ್ಮ ತಸ್ಮಾತ್ ಬ್ರಹ್ಮಣಿ ತೇ ಸ್ಥಿತಾಃ. ನ ಪ್ರಹೃಷ್ಯೇ ಪ್ರಿಯಂ ಪ್ರಾಪ್ಯ ನೋ ದ್ವಿಜೇ ಪ್ರಾಪ್ಯ ಚ ಪ್ರಿಯಂ. ಸ್ಥಿರ ಬುದ್ಧಿರ ಸಮ್ಮೂಢ ಬ್ರಹ್ಮವಿದ್ ಬ್ರಹ್ಮಣಿ ಸ್ಥಿತಃ. ಬಾಹ್ಯ ಸ್ಪರ್ಶೇಶ್ವ ಸಕ್ತಾತ್ಮ ವಿಂದತ್ಯಾತ್ಮನಿ ಯತ್ ಸುಖಂ. ಸ ಬ್ರಹ್ಮ ಯೋಗ ಯುಕ್ತಾತ್ಮ ಸುಖಮಕ್ಷಯಮಶ್ನುತೆ. ಯೇ ಹಿ ಸಂಸ್ಪರ್ಶಜಾ ಭೋಗಾಃ ದುಃಖಯೋನಯ ಏವ ತೇ. ಆದ್ಯಂತವಂತಃ ಕೌಂತೇಯ ನ ತೇಷು ರಮತೆ ಬುಧಃ.
ஷ்னோதிஹைவயத்தோடம் பிராக்தரேரவிமோக்ஷணாத் காம க்ரோதோத்பவௌ வேகம் சயோக்தஸ்த சுகீ நரக யோந்த சுகோந்தரோ ராமக ததாந்தர் ஜோதிரேவயக தயோஹி பிரம்ம நிர்வாணம் பிரம்ம பூதோதிகச்சதி லபந்தே பிரம்ம நிர்வாணம் ரிஷய க்ஷீண கல்மஷாஹ சின்னத்வைதாய காத்மானஹ சர்வபூத ஹிதே ரதாஹ காம க்ரோத வியுக்தானாம் யதீநாய்யத சேதசாம் அபிதோ பிரம்ம நிர்வாணம் வர்த்ததே விதிதாத்மனாம் ஸ்பர்ஷான் கிருத்வா பகேர்பாஹ்யான் சக்ஷுச்சைவாந்தரேப்ருவோஹ பிராணாபானௌ சமௌ கிருத்வா நாசாப்யந்தரசாரிணௌ யதேந்திரியமனோ புத்திஹ முனிர்மோக்ஷபராயணஹ விகதேச்சாபயக்ரோதஹ யஸ்ததா முக்த ஏவ ஸஹ போக்தாரைஜ்ஞதபசாம் சர்வலோகமஹேஸ்வரம் சுஹ்ருதம் சர்வதானாம் ஞாத்வா மாம் சாந்தி மிருச்சதி ஓம் தத்ஸதிதி ஸ்ரீமத் பகவத்கீதாசு உபநிஷத்து ப்ரஹ்ம வித்யாயா யோக சாஸ்திரே ஸ்ரீ கிருஷ்ணார்ஜுன சம்வாதே கர்ம சந்நியாச யோகோ நாம பஞ்சமோத்யாயஹ ஓம் ஸ்ரீ பரமாத்மனே நமஹ அத சஷ்டோத்யாயஹ ஆத்ம சம்யம யோகஹ ஸ்ரீ பகவானுவாச அநாஸ்ருத கர்ம ஃபலம் பார்யம் கர்ம கரோதி யஹ ஸஸந்யாஸீ ச யோகீ ச நானிரக்னிர் ந சாக்ரியஹ யஸ்ஸந்யாஸமிருதி ப்ராஹுஹ யோகம் தௌ வித்தி பாண்டவ ந ஹ்யஸந்யஸ்த ஸங்கல்பஹ யோகீ பவதி கஷ்டன ஆருருக்ஷோர்முனிர்யோகம் கர்ம காரணமுச்யதே யோகாரூடஸ்ய தஸ்யைவ சமஹ காரணமுச்யதே யதா ஹீனேந்த்ரியார்த்தேஷு ந கர்மஷ்வனுஷஜ்யதே சர்வசங்கல்பசந்யாஸீ யோகாரூடஸ்ததோச்யதே உத்தரேதாத்மனாத்மானம் நாத்மானாமவஸ்பாதயேத் ஆத்மைவ ஹ்யாத்மனோ பந்துஹ ஆத்மைவ ரிபுராத்மனஹ பந்துராத்மாத்மனஸ்தஸ்ய யேனாத்மைவாத்மனாஜிதஹ அநாத்மனஸ்து சத்ருத்வே வர்த்தேதாத்மைவ சத்ருவத் ஜிதாத்மன பிரசாந்தஸ்ய பரமாத்மா சமாஹிதஹ சீதோஷ்ணசுகதுக்கேஷு ததாமானாபமானயோஹ ஞான விஞ்ஞான த்ருப்தாத்மா கூட்டஸ்தோ விஜிதேந்திரியஹ யுத்தயத்யுஜ்யதே யோகி சமலோஷ்டாஷ்ம காஞ்சனஹ சுஹ்ரன்முத்ராரியுதாசீன மத்யஸ்தேஷ்வேஷ பந்துஷு சாதுஷ்வபி ச பாபேஷு சமபுத்திர் விசிஷ்யதே யோகீ யுஞ்சீத சததம் ஆத்மானம் ரஹசி ஸ்திதஹ ஏகாகி யதசித்தாத்மா நிராஷேரபரிக்ரஹஹ சுசௌ தேசே பிரதிஷ்டாப்ய ஸ்திரமானசமாத்மனஹ ஞாத்ருச்ருதன்னாதி நீசம் சைலாஜினகுஷோத்தரம் தத்ரைகாக்ரம் மனஃ க்ருத்வா யதச்சித்தேந்திரியக்ரியஹ உபவேஷ்யாசனே யுக்ஞாத் யோகமாத்ம விசுத்தயே சமங்காய சிரோ க்ரீவம் தாரயன் அசலம் ஸ்திரக சம்ப்ரேஷ்ய நாசிகாக்ரம் த்வம் திசச்சானவலோகயன் பிரசாந்தாத்மா விகத பீஹி ப்ரஹ்மச்சாரி வ்ரதே ஸ்திதக மனசையம்ய மச்சித்தக யுக்த ஆசீத மத்பரஹ யுஞ்சன்னேவம் சதாத்மானம் யோகீ நியத மானசஹ சாந்தின்நிர்வாண பரமாம் மத்சம்ஸ்தாமதிகச்சதி நாத்யஷ்ணனஸ்தி யோகோஸ்தி நசைகாந்தமனஷ்ணதஹ நசாதி ஸ்வப்னசீலஸ்ய
जाग्रतो नैव चार्जुन युक्ताहारविहारस्य युक्तचेष्टस्य कर्मसो युक्तस्वप्नावबोधस्य योगो भवति दुःखः यदा विनियतं चित्तम् आत्मन्येवावतिष्ठते निःस्पृहस्सर्वकामेभ्यः युक्त इत्युच्यते तथा यथा दीपो निवातस्थः नेतते सोपमास्मृता योगिनो यदचित्तस्य युञ्जतो योगमात्मनः यत्रो परमदे चित्तं निरुद्धं योगसेवया यत्र चैवात्मनात्मानं पश्यन्नात्मनि तुष्यते सुखमाद्यन्तिकै यच्छत् बुद्धिग्राह्यमदीन्द्रियं वेति यत्र न चैवायं चितश्चलति तत्त्वतः यल्लब्ध्वा चापरल्लाभं मन्यते नातिकन्ततः यस्मिन् तथो न दुःखेन गुरुणापि विचाल्यते तद्विद्या दुःखसंयोगवियोगयोगसंहितं तविनिश्चयेन योक्तव्यः योगानिर्विण्ण योगो निर्विण्णचेतसा सङ्कल्पप्रभवान् कामान् त्यक्त्वा सर्वानशेषतः मनसैवेन्द्रियग्रामं विनियम्य समन्ततः शनै शनैरुपरमेद्बुद्ध्या धृतिगृहीतया आत्मसंस्थं मनः कृत्वा न किञ्चिदपि चिन्तयेत् यतो यतो निश्चरति मनः सञ्चलमस्थिरं ततस्ततो नियम्यैतत् आत्मन्येव वशन्नयेत् प्रशान्तमनसं हीनं योगिनं सुखमुत्तमम् उपैते शान्तरजसं ब्रह्मभूतमकल्मषं युञ्जन्नेवं सदात्मानं योगी विगतकल्मषः सुखेन ब्रह्म संस्पर्शम् अत्यन्तं सुखमश्नुते सर्वभूतस्तथात्मानं सर्वभूतानि चात्मने ईक्षते योगयुक्तात्मा सर्वत्र समदर्शनः यो मां पश्यति सर्वत्र सर्वं च मयि पश्यति तस्याहन्न प्रणश्यामि स च मे न प्रणश्यति सर्वभूतस्थितयो मां भजत्येकत्वमास्थितः सर्वथा वर्तमानोऽपि स योगी मयि वर्तते आत्मौपम्येन सर्वत्र समं पश्यति योऽर्जुन सुखौ वा यदि वा दुःखं स योगी परमो मतः अर्जुन उवाच योयै योगस्त्वया प्रोक्तः साम्येन मधुसूदन एतस्याहन्न पश्यामि सञ्चलत्वास्थितिं स्थिरां सञ्चलं हि मनः कृष्ण प्रमाथे बलवदृढं तस्याहन्निग्रहं मन्ये वायोरिव सुदुष्करम् श्रीभगवानुवाच असंशयं महाबाहो मनो दुर्निग्रहञ्चलम् अभ्यासेन तु कौन्तेय वैराग्येण च गृह्यते असंयतात्माना योगः दुष्प्राप इति मे मतिः वश्यात्मना तु यतता शक्यो वाप्तुमुपायतः अर्जुन उवाच अयति श्रद्धयोपेतः योगाचरितमानसः अप्राप्य योगसंसिद्धिं काङ्गतिं कृष्ण गच्छति कच्चिन्नो भयविभ्रष्टः छिन्ना भ्रमिव नश्यति अप्रतिष्ठो महाबाहो विनोडो ब्राह्मणः पथि एतन्मे संशयं कृष्ण चेतुमर्हस्य शेषतः त्वदन्यसंशयस्यास्य चेतानः ह्युपपद्यते श्रीभगवानुवाच पार्थनैवेह नामत्र विनाशस्तस्य विद्यते न हि कल्याणकृत् कश्चित् दुर्गतिं तात गच्छति प्राप्य पुण्यकृतान् लोकान् उषित्वा शाश्वती समाः
तुचीनां ते मदाङ्घेः योगभ्रष्टोऽभिजायते अथवा योगिनामेव कुले भवति धीमताम् एतद्धि दुर्लभतरं लोके जन्म यदि दृशं तत्र तं बुद्धिसंयोगं लभते पौर्वदेहिकं यतते च ततो भूयः तं सिद्धौ कुरु नन्दन पूर्वाभ्यासेन तेनैव क्रियते ह्यवशोऽपि सः जिज्ञासुरपि योगस्य शब्दब्रह्माति वर्तते प्रयत्नाद्यतमानस्तु योगी संशुद्ध किल्बिषः अनेकजन्म संसिद्धः ततो याति परां गतिं तपस्विभ्योऽधिको योगी ज्ञानेभ्योऽपि तदोऽधिकः कर्मेभ्यश्चाधिको योगी तस्माद्योगी भवार्जुन योगिनामपि सर्वेषां मद्गतेनान्तरात्मना श्रद्धावान् भजते यो मां समे युक्ततमो मतः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्याया योगशास्त्रे श्रीकृष्णार्जुनसंवादे आत्मसंयमयोगो नाम षष्ठोऽध्यायः।